श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं काररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं लीं श्रीं
हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि
सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हालरात्रि सर्वस्यं
कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्ववश्यं कुरु कुरु
वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं ह्लीं श्रीं हररात्रि सर्वशं कुरु कुरु वीर्यं देहि देहि गणेश्वर्यै नमः।